ॐ श्री साईनाथाय नमः। ॐ श्री लक्ष्मीनारायणाय नमः। ॐ श्रीकृष्णरामशिवमरुत्यादिरूपाय नमः। ॐ शेषशायिने नमः। ॐ गोदावरीतटशिलाधिवासिने नमः। ॐ भक्तहृदयाय नमः। ॐ सर्वभ्रूनिलयाय नमः। ॐ भूतवासाय नमः। ॐ भूतभविष्यभाववर्जिताय नमः। ॐ कालातीताय नमः। ॐ कालाय नमः। ॐ कालकालाय नमः। ॐ कालदर्पदमनाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ अमर्त्या नमः। ॐ मृत्युञ्जय अभयप्रदाय नमः। ॐ जीवधाराय नमः। ॐ सर्वाधाराय नमः। ॐ भक्तगणसमर्थाय नमः। ॐ भक्तगणप्रतिज्ञाय नमः। ॐ अन्नवस्त्रदात्रे नमः। ॐ आरोग्यक्षमदात्रे नमः। ॐ धनमङ्गलदात्रे नमः। ॐ हृदि श्रीधिदात्रे नमः। ॐ पुत्रमित्रकळत्रबन्धुदात्रे नमः। ॐ योगक्षेमवहाय नमः। ॐ आपदबान्धवाय नमः। ॐ मार्गबान्धवाय नमः। ॐ भक्तिमुक्तिस्वर्गापवर्गदाय नमः। ॐ प्रियाय नमः। ॐ प्रीतिवर्धनाय नमः। ॐ अन्तर्यामिने नमः। ॐ सच्चिदानन्दस्वरूपिणे नमः। ॐ नित्यानन्दाय नमः। ॐ परमसुखदाय नमः। ॐ परमेश्वराय नमः। ॐ परं ब्रह्मणे नमः। ॐ परमात्मने नमः। ॐ ज्ञानस्वरूपिणे नमः। ॐ जगतपित्रे नमः। ॐ भक्तानां मातृधातुपितामहाय नमः। ॐ भक्तभयप्रदाय नमः। ॐ भक्तपराधीनाय नमः। ॐ भक्तानुग्रहकातराय नमः। ॐ शरणागतवत्सलाय नमः। ॐ भक्तिशक्तिप्रदाय नमः। ॐ ज्ञानवैराग्यदाय नमः। ॐ प्रेमप्रदाय नमः। ॐ संशयहृदयदौर्बल्यपापकर्मवासनाक्षयकराय नमः। ॐ हृदयग्रन्थिभेदकाय नमः। ॐ कर्मध्वंसिने नमः। ॐ शुद्धसत्यस्थिताय नमः। ॐ गुणातीतगुणात्मने नमः। ॐ अनन्तकल्याणगुणाय नमः। ॐ अमितपराक्रमाय नमः। ॐ जयिने नमः। ॐ दुर्धर्षाक्षप्राय नमः। ॐ अपराजिताय नमः। ॐ त्रिलोकेष्वभिघातगतये नमः। ॐ अशक्यरहिताय नमः। ॐ सर्वशक्तिमूर्तये नमः। ॐ स्वरूपसुन्दराय नमः। ॐ सुलोचनाय नमः। ॐ ब्रह्मरूपविश्वमूर्ताय नमः। ॐ अरूपव्यक्ताय नमः। ॐ अचिन्ताय नमः। ॐ सूक्ष्माय नमः। ॐ सर्वान्तर्यामिने नमः। ॐ मनोवागातीताय नमः। ॐ प्रेममूर्ताय नमः। ॐ सुलभदुर्लभाय नमः। ॐ असहाय सहायाय नमः। ॐ अनाथनाथदीनबान्धवाय नमः। ॐ सर्वभारभूते नमः। ॐ अकर्मानेककर्मसुकर्मिणे नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ तीर्थाय नमः। ॐ वासुदेवाय नमः। ॐ सताङ्गतये नमः। ॐ सत्परायणाय नमः। ॐ लोकनाथाय नमः। ॐ पावनानसाय नमः। ॐ अमृतांशवे नमः। ॐ भास्करप्रभाय नमः। ওং ব্রহ্মচারী তপশ্চার্যাদি সুব্রতায় নমঃ। ওং সত্যধর্মপরায়ণায় নমঃ। ওং সিদ্ধেশ্বরায় নমঃ। ওং সিদ্ধসংকল্পায় নমঃ। ওং যোগেশ্বরায় নমঃ। ওং ভগবতে নমঃ। ওং ভক্তবৎসলায় নমঃ। ওং সৎপুরুষায় নমঃ। ওং পুরুষোত্তমায় নমঃ। ওং সত্যতত্ত্ববোধকায় নমঃ। ওং কামাদিষড়বৈরিধ্বংসিনে নমঃ। ওং অভেদানন্দানুভবপ্রদায় নমঃ। ওং সর্বসমর্থসমতায় নমঃ। ওং শ্রী দক্ষিণমূর্তায় নমঃ। ওং শ্রী ভেঙ্কটশরণমায় নমঃ। ওং অদ্ভুতানন্দাচার্যায় নমঃ। ওং প্রপন্নাথিহরায় নমঃ। ওং সংসার সর্বদুঃখ ক্ষয়করায় নমঃ। ওং সর্ববিধ সর্বতোমুখায় নমঃ। ওং সর্ব অন্তর্বহিস্থিতায় নমঃ। ওং সর্বমঙ্গলকরায় নমঃ। ওং সর্বাভীষ্টপ্রদায় নমঃ। ওং শ্রী সমরস সন্মার্গস্থাপনায় নমঃ। ওং শ্রী সমর্থ সদ্গুরু সাইনাথায় নমঃ।